वैष्णवी भार्गवी वाग्देवी त्रिगुणात्मिके विन्ध्यविलासिनि वाराहि त्रिपुराम्बिके वैष्णवी भार्गवी वाग्देवी त्रिगुणात्मिके विन्ध्यविलासिनि सिद्ध्यर्थमिष्टकाम्या मनोवाञ्छावलसिद्ध्यर्थं वर्षे वर्षे पूजाञ्च करिष्ये तदङ्गत्वेन कलशपूजाञ्च करिष्ये ओम कलशस्य मुखे विष्णु कंठे रुद्रमासुरः मूले तत्वस्य మైన పార్వతి రావే తదియనోములను మాకు సగిన మాతవు నీవే పడతులకు ప్రాణమైన పార్వతి రావే తదియనోములను మాకు సగిన మాతవు నీవే మాంగళ్యం ప్రాణమైన పడతులమమ్మ మంజు ముత్యాల మనసున్న మంజులవమ్మ हरिद्रादि कुंकुमान् समर्पयामि पुष्पैः सह पूजयामि गणपति नालुगु पूल पेट्टु ओम सुमुखाय नमः ओम एकदंताय नमः ओम कपिलाय नमः ओम गजकर्णकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम धूम्रकेतवे नमः ओम गणाध्यक्षाय नमः दीपं दर्शयामि धूपदीपानन्तरं मुख्याचमनीयं समर्पयामि ओम पंडुवे नीळ्ळु गणपति नैवेद्यं ओम भूर्भुवः वरसिद्धि विनायक स्वामी देवताभ्यो नमः फलोपहार नैवेद्यं समर्पयामि मंगलारती मंगलारती इसको आरती చేయండి गणपते गणेशस्वामा होर्वे प्रातवंग वीनाम्न रुते पत्रीयते किंचनारे महामत्कम्मा कवं चित्रमस्य श्रीमन् महागणाधिपतये नमः ओम कर्पूर मंगल महानीराजन दीपं दर्शयामि चुकनीले उत्तर नीराजनं दर्शयामि नीराजनानन्तरं मुखे आचमनीयं समर्पयामि नमो पार्वतीपते हर हर महादेव ओम नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते स्थूलंबोदराय एकदंताय विघ्नाय शरणागच्छति एकावती द्विपदी सचतुष्पदी अष्टावती नवावती बभूवी सहस्राक्षरा परमे व्योम षोडश गुरुदेवताभ्यो नमः पुष्पं तो नीडिदवे ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे सुधातिमनीयं समर्पयामि वस्त्रं किच्चिनरम् अभिवस्त्रा सुवस्त्रान्यर्षाभ्येनो सुधा पूजमानम् अभिचन्द्राभक्तवेनो हिरण्यां झस्वान् व्रजिनो देव सोमः वस्त्रं समर्पयामि अक्षिन्द्रयेण अभिवस्त्रार्थमक्षतान् समर्पयामि यज्ञोपवीतार्थमक्षतान् समर्पयामि गन्धं गन्धमायुक्तेजो ददाति अघोरेभ्यो नघोरेभ्यो घोरघोरतरेभ्यो सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः उत्तरनीराजनं दर्शयामि नमो पार्वतीपते हर हर महादेव।